हरिः ओं सुप्रभातं नमांसि स्वस्ति सर्वेभ्यः 25-द्विसहस्रतमेऽब्दे अक्टोबर् मासस्य षड्विंशः दिनाङ्कः अद्यतनं पञ्चाङ्गं कलियुगाब्दः सप्तविंशत्युत्तर 1शताधिक 5सहस्रं श्रीविश्वावसुनाम संवत्सरः दक्षिणायनं शरदृतुः कार्तिकमासः सौरमानरीत्या तुलामासस्य नवमं दिनं शुक्लपक्षः तिथिः पञ्चमी भानुवासरः नक्षत्रं ज्येष्ठा योगः शोभनः करणं भवः तदुपरि बालवः कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु सर्वेषाम् आयुरारोग्य सौख्यमस्तु आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु सत्सङ्गप्राप्तिरस्तु सर्वे देशसेवा सन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु शुभदिनम् इति श्रीमती मुक्तुलक्ष्मीः गीर्वाणी।